अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। पोषण सुरक्षा कुपोषणोन्मूलने CSR इत्यस्य भूमिकायां केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य सम्मेलन विशेषस्य कुर्यात् उद्घाटनं। प्रधानमन्त्रिणः मोदिनः सहकारतः समृद्धि इत्येतत् चिन्तनं साकारं कर्तुं विशिष्टः पदक्षेपः एषः। उत्तरप्रदेशे अद्य निर्वाचन आयोगः मतदातृनामावल्याः प्रथमप्रारूपं प्रकाशयेत्। नामावल्याः प्रकाशनस्य अनन्तरं मतदातारः स्वनाम स्थानसङ्केतम् अथ अन्यविवरणानि परिशीलयितुं शक्नुयुः। लक्ज़मबर्ग देशस्य यात्राम् अद्य कुर्यात् विदेशमन्त्री डॉ एस जयशङ्करः। लक्ज़मबर्ग देशस्य उपप्रधानमन्त्रिणा विदेशमन्त्रिणा वरिष्ठनेतृभिः अथ भारतीयसमुदायेन च सह कुर्यात् असौ मेलनम्। वेनेजुएला देशस्य उपराष्ट्रपतिपदासीना डेल्सी रोड्रिगेज इत्यसौ मध्यावधि राष्ट्रपतिरूपेण शपथग्रहणम् अकरोत्। देशस्य पूर्वराष्ट्रपतेः मादुरो इत्येषः न्यायालये उपस्थितः कृतः। निकोलस मादुरो इत्यसौ आत्मानं निर्दोषत्वेन ख्यापितवान्। खेलो इंडिया बीच गेम्स इत्याख्यायाः प्रतियोगितायाः अद्य द्वितीयं दिनं बीच फुटबॉल इत्यनया स्पर्धया भवेत् अद्यतनदिवसस्य आरम्भः। महिला पुरुषयोः वर्गयोः भवेयुः दलस्पर्धाः। अथ वार्ताः विस्तरेण। सोमनाथ मन्दिरं भारतस्य 12 ज्योतिर्लिङ्गेषु प्रथमम् अस्ति। एतत् मन्दिरं भारतीयसभ्यतायाः आस्थायाः च प्रतीकभूतमस्ति। एतस्मिन् मन्दिरे जातस्य प्रथमाक्रमणस्य ऐषमः सहस्रवर्षाणि पूर्णानि जातानि। 26+1 वर्षे महमूद गजनवी द्वारा आरब्धस्य आक्रमणक्रमस्य अनन्तरमपि एतत् मन्दिरं पुनः प्रतिष्ठितं जातम्। स्वतन्त्रतायाः अनन्तरं सरदार वल्लभभाई पटेल वर्यः एतस्य पुनर्निर्माणं कारितवान्। प्रधानमन्त्री नरेन्द्र मोदी एतदवसरे मन्दिरमालक्ष्य विस्तृतं लेखं प्रकाशितवान्। असौ सोमनाथमन्दिरे विशिष्टाम् आस्थाम् उपस्थापयत्। अथ लिखितवान् यत् एतत् मन्दिरं विनाशात् विजयं यावत् अद्भुतगाथां प्रकाशयति। विश्वासस्य आशायाः च प्रकाशभूतम् एतत् मन्दिरम् अद्यापि लोके आशाप्रकाशं प्रसारयति इति। प्रधानमन्त्रिणा नरेन्द्रमोदिना सोमनाथ मन्दिरसम्बद्धे लेखे अनेके विद्वांसः स्वीयाभिप्रायान् प्रकटितवन्तः। एतस्मिन् क्रमे इतिहासज्ञः प्रोफेसर हीरामन तिवारी इत्यसौ उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदी यं लेखं लिखितवान् सः सर्वैः अवगन्तव्यः, यतोहि एषः लेखः देशस्य गौरवशालिनीम् इतिहासगाथां प्रकाशयति। असौ उक्तवान् यत् सत्स्वपि आक्रमणेषु सोमनाथमन्दिरं दृढम् आसीत्। अथ स्वतन्त्रतायाः अनन्तरम् एतस्य पुनर्निर्माणस्य अनन्तरम् अद्यावधि यावत् यदा नाम प्रधानमन्त्री मोदी ऐतिहासिकमन्दिराणां जीर्णोद्धारार्थं सर्वथा सन्नद्धः भवति, एतस्मिन् अवधौ भारतस्य चिन्तने विशेषपरिवर्तनम् आगतम् इति। विकास एक तरफ हो रहा है, दूसरी ओर भारतीयों को, हिंदुओं को, भारतवंशियों को अपने मूल से जोड़े रहने के जो हमारे मार्ग हैं, जो माध्यम हैं, जो स्थान हैं, जो संस्कृति के जो प्रमाण हैं, उनको स्मृत। तो इस लेख में बहुत सुंदर ढंग से उन्होंने लिखा है कि भारत का विकास होगा और भारत का जो वंशी भारत के जो लोग हैं, जब भी सोमनाथ को के बारे में सोचते हैं तो उनका उत्साह बढ़ता है। वो डरते नहीं, वो घबराते नहीं, वो दुखी नहीं होते। हमको आगे बढ़ते रहना है। प्रधानमन्त्रिणः लेखम् आधृत्य महन्तश्रीः राजूदासः स्वप्रतिक्रियापरं चलच्चित्रं प्रकाशितवान्। असौ कथितवान् प्रधानमन्त्रिणः मोदिनः प्रभृतीनां नेतॄणां कारणेन एव भारतं परतन्त्रतायाः मानसिकतां परित्यज्य स्वीयरिक्थेषु गर्वानुभूतिं समारभत इति। जिस प्रकार से आतंक विचार को बढ़ाने वाला षड्यंत्रकारी, पापाचारी, विधर्मी राक्षसों ने सोमनाथ मंदिर पर अटैक किया, लेकिन आज उसका अस्तित्व बरकरार है। देखकर अच्छा लगा जब देश के माननीय प्रधानमंत्री जी ने उसको ट्वीट किया, लेकिन
एक भी देश के नेताओं ने, विपक्ष के नेताओं ने इस विषय को ट्वीट नहीं किया, याद नहीं किया। लेकिन आभार व्यक्त करता हूं माननीय प्रधानमंत्री जी का कि प्रधानमंत्री जी लगातार दुनिया में सनातन धर्म संस्कृति को आगे बढ़ाने के लिए कार्य और काम कर रहे हैं। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य नवदिल्ल्यां विज्ञानभवने एनडीडीबी फाउंडेशन फॉर न्यूट्रिशन इत्यनेन आयोजितस्य CSR कॉन्क्लेव इत्याख्यस्य सम्मेलनस्य उद्घाटनं कुर्यात्। एतस्य सम्मेलनस्य विषयः अस्ति पोषण सुरक्षा अथ कुपोषणोन्मूलने नैज सामाजिकानां च उत्तरदायित्वभूमिका इति। देशे कुपोषणम् अपसारयितुम् अथ पोषणस्य सुरक्षार्थम् एषः विशिष्टः पदक्षेपः अस्ति। कार्यक्रमे केन्द्रीयमन्त्रिणौ राजीवरञ्जन सिंहः, अन्नपूर्णा देवी अथ सहकारिता राज्यमन्त्री कृष्णपाल गुर्जरः अथ एनडीडीबी इत्यस्य अध्यक्षः डॉक्टर मीनेश शाहः अपि उपस्थिताः भवेयुः। उत्तरप्रदेशस्य निर्वाचनसूच्याः प्रथमप्रारूपमद्य प्रकाशितं भवेत्। मुख्यनिर्वाचनाधिकारी राज्यस्य सर्वेभ्यः मान्यताप्राप्तेभ्यः राजनीतिकदलेभ्यः एतस्याः मतदातृनामसूच्याः मुद्रितप्रतिम् अपि प्रदद्यात्। निर्वाचननामावल्याः प्रारूपं तावत् मुख्यनिर्वाचनाधिकारिणः अथ जनपदनिर्वाचनाधिकारिणः च अन्तर्जालपटलयोः अपि उपलब्धं भवेत्, येन नागरिकाः अथ राजनीतिकदलानि च नामावलीप्रारूपस्य अवलोकनं कर्तुं शक्नुयुः। एतेन सहैव अनुपस्थितानां, स्थानान्तरितानां, मृतानाम् अथ पुनरावृत्तनाम्नां मतदातॄणां सूच्यः अपि अध्यन्तर्जालं स्थापिताः भवेयुः इति। विदेशमंत्री डॉक्टर एस जयशंकरः पेरिस इत्यत्र फ्रांस इंडिया चेम्बर ऑफ कॉमर्स एंड इंडस्ट्री इत्येतद्वारा आयोजिते फ्रेंच इंडियन यंग टैलेंट्स इत्याख्ये कार्यक्रमे प्रतिभागिभिः सह संवादं कृतवान्। असौ विश्वे जायमानेषु व्यापकपरिवर्तनेषु चर्चां कृतवान् अथ प्रवर्तमाने वैश्विकपरिदृश्ये भारत फ्रांस देशयोः मिथः जायमानस्य सहयोगस्य महत्त्वम् उल्लिखितवान्। डॉक्टर जयशंकरः तत्र उक्तवान् यत् देशयोः मिथः प्रवर्तमाना सहभागिता नवाचाराय, प्रतिभाविकासाय अथ रणनीतिकसहयोगाय नूतनदिशां प्रददाति। अनेन युवसन्ततिः वैश्विकावसरेभ्यः सज्जा जायमाना अस्ति इति। इतः परं विदेशमन्त्री डॉक्टर एस जयशंकरः लग्जमबर्ग देशस्य यात्रामद्य कुर्यात्। तत्र असौ लग्जमबर्ग देशस्य उपप्रधानमन्त्रिणं, विदेशमन्त्रिणं, वरिष्ठनेतॄन् च सम्मिलेत्। सहैव भारतीयसमुदायस्य विशिष्टजनैः च सह अपि असौ संवादं कुर्यात्। वेनेजुएला देशे उपराष्ट्रपतिपदासीना डेल्सी रोड्रिगेज इत्यसौ सोमवासरे देशस्य मध्यावधि राष्ट्रपतिरूपेण शपथवचनं स्व्यकरोत्। एषः घटनाक्रमः तदा समक्षमागतः यदा राष्ट्रपतिः निकोलस मादुरो इत्यसौ संयुक्तराज्यामेरिकादेशे मादकद्रव्यसम्बद्धे प्रकरणे न्यूयॉर्क इत्यत्र एकस्मिन् न्यायालयीयवादक्रमे उपस्थितः जातः। एतस्य अनन्तरं संयुक्तराज्यामेरिका प्रशासनस्य कार्याचरणेन मादुरो इत्यसौ प्रशासनात् अपसारितः। डेल्सी रोड्रिगेज इत्यनयाः शपथग्रहणस्य अनन्तरं वेनेजुएला देशे अथ अन्ताराष्ट्रियस्तरे संघर्षः इतोपि अभिवृद्धः अस्ति इति। भारतीयतटरक्षकबलं प्रथमं स्वदेशनिर्मितं समुद्रप्रताप इत्याख्यं प्रदूषणनियन्त्रणपोतम् आप्नोत्। रक्षामन्त्री राजनाथसिंहः गोवाराज्ये एतस्य पोतस्य शुभारम्भं कृतवान्। एषः पोतः तावत् समुद्रे प्रदूषणनियन्त्रणनियमानां प्रवर्तने, समुद्रविधिप्रवर्तने, अन्वेषणसंरक्षणादिषु अभियानेषु च महत्त्वपूर्णां भूमिकां निभालयेत् इति। नेशनल शेड्यूल्ड ट्राइब्स फाइनेंस एंड डेवलपमेंट कॉर्पोरेशन अथ ऑयल एंड नेचुरल गैस कॉर्पोरेशन इत्यनयोः मिथः विशिष्टा सहमतिः अभवत्। एतस्याः सहमत्याः अनुसारं ONGC इत्यस्य CSR इत्येतस्य अन्तर्गतं प्रदास्यमानः धनराशिः एकलव्य मॉडल रेजिडेंशियल स्कूल्स इत्येतेषां विद्यालयानां संरचनानिर्माणे अथ योग्यताविस्तरे व्ययीकरिष्यते। एतस्मिन् अवसरे जनजातीयकार्यमन्त्रालयस्य सचिवपदासीना रञ्जना चोपड़ा इत्यसौ अकथयत् यत् एकलव्य मॉडल इत्याख्याः आवासीयविद्यालयाः जनजातीयसमुदायस्य विद्यार्थिभ्यः आधुनिकशिक्षाप्रदानेन सह तेषाम् उज्ज्वलभविष्यस्य आधारशिलां स्थापयन्ति। मन्त्रालयः एतेषां विद्यालयानां विस्तारार्थं निरन्तरं प्रयासरतः अस्ति। अथ एतेन सहयोगेन एतेषां विद्यालयानां गुणवत्ता,
प्रसृतिः च इतोपि जायमाना अस्ति इति। भारतीय संविधानस्य तावत् प्रथमवारं कश्मीरी भाषायाम् अनुवादः जातः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कश्मीरी भाषायाम् अनूदितं संविधानं लोकार्पयत्। केन्द्रीय विधिमन्त्रालयस्य अथ कश्मीर विश्वविद्यालयस्य दलेन संविधानस्य एषः अनुवादः कृतः। एषः च ऐतिहासिकः पदक्षेपः कथ्यमानः अस्ति। कश्मीरी भाषायां संविधानस्य अनुवादेन कश्मीरवासिनः तेषाम् अधिकारादीनाम् अधिगमं सरलतया कर्तुं प्रभवेयुः। एतत् कथ्यमानमस्ति यत् स्थानीयभाषायां संविधानस्य अनुवादस्य अनन्तरं जनाः संविधानम् उत्तमरीत्या अवगमिष्यन्ति इति। संस्कृतभाषायाः प्रचारप्रसारार्थं भारतप्रशासनं विविधान् प्रकल्पान् उपक्रमान् च सञ्चालयति। प्रतिराज्यमपि अनेके कार्यक्रमाः आयोज्यन्ते। एतस्मिन्नेव क्रमे संस्कृतस्य अध्ययनम् अथ व्यापकप्रचाराय गुजरातराज्य संस्कृत बोर्ड इत्यनेन गुजरातराज्यस्य राजधान्यां गान्धीनगरे संस्कृतविमर्शः इति नाम्ना कार्यक्रमः अनतिचिरम् एव आयोजितः। कार्यक्रमस्य एतस्य अध्यक्षतां गुजरातराज्य संस्कृत बोर्ड इत्यस्य अध्यक्षः हिमाञ्जयपालीवालः अकरोत्। संस्कृतविदुषां शिक्षाविदां च उपस्थितौ एषा संगोष्ठी सफलतया आयोजितं गता। एतस्मिन् कार्यक्रमे संस्कृतभाषायाः महत्त्वं, संस्कृतस्य व्यावहारिकोपयोगम् अथ भारतीयसंस्कृत्याम् एतस्याः अद्वितीयं योगदानमालक्ष्य विशिष्टा चर्चा समभवत्। गुजरात राज्य संस्कृत बोर्ड इत्यस्याः परिषदः परिसरस्थितस्य वटवृक्षस्य अधः भाषारूपी संस्कृतवटवृक्षरक्षणपरः एषः कार्यक्रमः समाजायत इति विशेषः अवधानयोग्यः च। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।